परमेश्वरः अर्थात् दक्षिणामूर्तिरूप परमेश्वरः सदैव षोडशवार्षिकः भवति। आत्मशक्ति अमृतस्य आस्वाद प्रमोदे रसिकः भवति इत्यादि। तत्र स्वभावतः न भवति। अत्र तिम्पिनी चर्वण न्यायेन निजानन्दैक तृप्तः सन् किञ्चित् बहिर्मुखतया तत्र सद्वितीयत्व तत्र रस्य रसिकत्व भावं यद्वा भोक्तृभोग्य भावं स्वस्मिन् परिकल्प्य स एव परमेश्वरः प्रमोदरसिकः युवा तिष्ठति इत्यादि च असंकुचित विभवः परमेश्वरो ही शुश्रूषुः। तो अत्र त्रिदेवानाम् अपि त्रिदेवानां सृष्टृत्वं पालकत्वं संहर्तृत्वं तद्भवति केवलं प्रतिभुवः अधमरण्यत्वादिवत्। यदि प्रतिभुवः ये बैंक लोन इत्यादि अस्य यः कश्चित् साक्षी निमित्तः भवति तस्य अधमरण्यत्वं नामतः एव भवति। तो एवमेव घटादिनिर्माणे कुलालादीनां मुद्गरनिपातादि भी घटचूर्णने कस्यचित् तत्र ध्वंसकस्य यद्वा पुनः मृत्तिका भावं प्रापकस्य एतेषां केवलं तत्र निमित्तम् एव तावद् भवति। वस्तुतः जगज्जन्मादि हेतुत्वं परमेश्वरस्य एव भवति। परमेश्वरो हि सुशिक्षुः भंग्या स एव पालकः स एव अत्र तु प्रोक्तं किं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीश स्थिरयते सलापूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः। परम्बिकायाः भ्रूलतिकयोः क्षणचलितयोः भ्रूलतिका संचालनेन आज्ञापिता पंचदेवाः स्वस्वकृत्येषु प्रवर्तन्ते स्वतः एतेषां सामर्थ्यं नास्ति। अतएव आपाततः जगज्जन्मादि तत्सर्वं कस्य भवति परमेश्वरस्य एव भवति। अतएव परमेश्वरस्य असंकुचित विभवः परमेश्वरस्य वैभवः असंकुचितं भवति। तत्र अन्य प्रेरणया और किंचित कर्तृत्व किंचित ज्ञातृत्व किंचित भोक्तृत्व क्वचित कादाचित कत्वादि दोष विमुक्तः असंकुचितः विभवः भवति परमेश्वरस्य। सोकामयत बहुश्याम इति बहु प्रपंच भवनाय आत्मनो मायालक्षणाम् इच्छारूपां शक्तिम् आश्रयति स तपो तप्यत स तपस्तप्त्वा स तपस्वरूपिकया ज्ञानात्मिकया शक्त्या सकल जीव कर्मानुगुण तत्तत् शरीर सामग्रीम् आलोचयति। आलोच्य च संकल्पित सकल कर्ण विदग्धया क्रियाशक्त्या इदं सर्वम् अस्ति। उपनिषत्सु केवलं तत्र दिङ्मात्रं दीयते। तर्ह्यैव वेदान्तशास्त्रे गुरुः लब्धागमः। उपनिषदर्थः उपनिषत्पदार्थः उपनिषत्तात्पर्यं तत्सर्वं गुरुपरम्परया एव अधिगन्तुं शक्यते। तो ज्ञानेच्छा क्रिया चित्परा इत्यादि शक्तीनाम् उपनिषत्सु क्व प्रमाणं प्राप्यते तत्र उच्यते श्रीकण्ठाचार्येण इति तपस्तप्त्वा तपः किं यस्य ज्ञानमयं तपः। ज्ञानरूप तपः स्वरूप क्रियायाः भवति ज्ञानात्मिका शक्ति ज्ञानशक्ति। संकल्पितः स ईक्षत सो कामयत तद्भवति क्रियाशक्ति। सकल कर्ण विदग्धया क्रियाशक्ति इदं सर्वम् असृजत इति इच्छाशक्ति। तो ज्ञान इच्छा क्रिया शक्ति भित्तौ निखिल जगत चित्रम् उन्मीलयति। तत् भित्तिः अपि परमेश्वरेणैव स्वयं स्वस्मिन् कल्प्यते। इदं सर्वम् तत्सृष्ट्वा तदेवानुप्राविशत्। एवं षट्त्रिंशत्तत्त्वात्मकं प्रपञ्चं सकलभुवनात्मकं लोकात्मकं वा प्रपञ्चं सृष्ट्वा तमेव अनुप्रविशत प्राविशत हन्त इमे जीवेन आत्मना प्राविशानीति इति सकल कार्य जातम् अनुप्रविश्य शक्ति त्रय संबंधेन त्रिगुण भिन्न मूर्ति त्रयादि प्रपंच रूपो भवति। तो अत्र साधितं श्रीकण्ठाचार्येण अदेव सूक्ष्मेक्षिकया तत्र साधितं यत् त्रिदेवानां अर्थात्
ब्रह्म विष्णु रुद्राणां स्वातंत्र्येण जगज्जन्मादि हेतुत्वं न भवति। और एतेषां यत् एभ्यः यत् सम्पाद्यते ज्ञानेच्छा क्रिया इत्यादि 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 शबलितत्वेन यत् सम्पाद्यते तत्सर्वं भवति आपाततः परमेश्वरस्य एव तत् कर्तृत्वादिकं सृष्टित्वादिकं भवति। किञ्चित् शिवार्गमणिदीपिका अवलोक्यते। श्रीकण्ठाख्यां शिवमूर्तिं क्रीडयन्तीम् अधितिष्ठति। तत्र त्रिविधो नरकादिनिपातनरूपः निग्रहः द्विप्रकारः भवति इति अप्पय्यदीक्षितः। बहूनां भवति क्षेमः द्वितीयनिग्रह अत्र निग्राह्य अनुग्रहार्थं तदितरानुग्राह्यार्थम्। ब्रह्मशब्दाविधेयः शिव एव सर्वसंहर्त्रा इत्यन्वयः उदाहरिते मन्त्रे आशिषे। यत्र मन्त्रम् उदाहरितम् आसीत् कः मन्त्रः समस्तसाक्ष्यं तमसः परस्तात् इव उदाहरिते मन्त्रे आशिष इति वर आविवेश इति विशेषणद्वयम् उदाहरिष्यमाण दशाव्ययवचन तात्पर्यवचने स्पष्टी भविष्यति इति मत्वा परमेश्वरस्य संहर्तृत्वे पूर्वपक्ष्य आपादितं दोषं परिहर्तुम् अनुभाषते यदुक्तम् इति अयमेव परिहाराभिसन्धिः। द्विविधो निग्रह अनुग्रहोद्देश्यः तद अनुद्देश्यस्य। अनुग्रह उद्देश्य निग्रह भवति अनुग्रहेणैव तत्र निग्रहः भवति। अनुग्रह उद्देश्यः तद अनुद्देश्यस्य। द्वितीय अनुग्रहः भवति निग्रह अनुद्देश्यः। अनुग्रहोद्देश्य अनुग्रह अनुद्देश्यः द्विप्रकारः निग्रहः भवति। एकस्तु यथा ये गजोद्धारे भवति गज तत्र ग्राहस्य गजस्य अनुग्रहार्थं ग्राहः निगृहीतः। द्वितीयः भवति केवलम् अनुग्रहः। यः स्वात्मा भेदेन यः अभ्युपगन्तुम् इच्छति यथा सनकादीनां नारदादि प्रसंगे तत्र अनुग्रहोद्देश्यः अनुग्रह अनुद्देश्यः तत्र न तत्र अनुग्रह अनुद्देश्यः निग्रहः भवति। अनुग्रह अनुद्देश्यः निग्रहः भवति आद्यस्त्रिविधः। अनुग्रहोद्देश्यः निग्रहः त्रिविधः निग्राह्य अनुग्रहार्थं तदितरानुग्रहार्थम् उभयानुग्रहार्थं त्रिप्रकारः निग्रहः भवति। निग्रह इति शैवागमिकेषु निग्रहः भवति और प्रतिभिज्ञा दर्शने यद्वा ईश्वराद्वैते भवति निग्रहः नाम तिरोधानम्। यत् तिरोधानं भवति स्वयं स्वात्मानं तिरोदधाति यस्य यं प्रति ईश्वरः तिरोहितः स तु वराकः स्वयमेव निगृहीतः। तो तादृशः निग्रहः भवति अनुग्रह अनुद्दिष्टः निग्रहः अनुद्देश्य निग्रहः। निग्राह्यानुग्रहार्थं तदितरानुग्रहार्थम् उभयानुग्रहः। निग्राह्यानुग्रहार्थं किम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी। तो तन्निग्रहः भवति शस्त्रपूता। तत्र लिखति भास्करानन्दनाथः असिधारा तीर्थे स्नाताः असुरादयः अपि परां गतिं प्राप्नुयुः इति कृत्वा भगवत्या ते निगृह्यन्ते। तत्र निग्रहेत्यनुग्रहः इत्युक्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रये। निग्राह्य अनुग्रहार्थं प्रथमः निग्रहः अर्थात अनुग्रहोद्देश्यः निग्रहः निग्राह्यानुग्रहार्थः तदितरानुग्रहार्थः। यदि यस्य असुरादीनां निग्रहेण देवादयः उपक्रियन्ते तद् भवति तद् इतरानुग्रहार्थः। उभयानुग्रहार्थश्च वा तत्र महिषादीनां निग्रहे महिषाणाम् अपि तत्र सायुज्यं प्राप्तं। पूजयेत् माहिषं रूपं येन
प्राप्तं सायुज्यमीशया किं वदति वो पूजयेत् माहिषं रूपं माहिषं ये पूजयेत् माहिषं येन प्राप्तं सायुज्यमीशया। तो तत्र तस्य महिषासुरस्य कृतेपि तस्यापि उद्धारः देवतानामपि उद्धारः एवं उभयानुग्रहार्थं यः निग्रहः भवति तद्भवति तृतीयः प्रकारः अनुग्रहोद्देश्य निग्रहस्य सदाचारानुवर्तनाद्यर्थः पुत्रादिनिग्रह आद्यः स तु सर्वथा न दोषः। ये पुत्रादिनिग्रह तत्रेषां पुत्रादीनां शासनं ताडनम् अवा तत्र पारुष्यादीनं पुत्रकलत्रादिषु शास्त्रसम्मतं वर्तते स तु सर्वथा न दोषः। द्वितीयस्तु उत्कृष्टानुग्रहार्थम् अपकृष्टनिग्रहः एकस्मिन् यत्र निधनं प्रापिते दुष्टचारिणी बहूनां भवति क्षेमं तत्र पुण्यप्रदो वधः। दुष्टचारिणी प्रापिते यत्र एकस्य निधने बहूनां क्षेमं भवति तत् स वधः पुण्यप्रदः। तर्हि एव प्रोक्तं किं ये किं वर्तते श्रीमद्भागवते वर्तते मोदेत साधुरपि वृश्चिकसर्पहत्या मोदेत साधुरपि वृश्चिकसर्पहत्या वृश्चिकानां सर्पाणां ये स्वभावतः एव दन्तशूकाः दशनशीलाः जनान् स्वभावतः एव हिंसितुं उत्पन्नाः तेषां निग्रहेण साधवः अन्यथा कारुणिकाः साधवः करुणानिघ्न हृदया सन्तः अपि साधवः मोदन्ते प्रसीदन्ते। मोदेत साधुरपि वृश्चिकसर्प हत्या हत्या इत्यस्मिन् तृतीया वर्तते रामसलाई महाभाग जी संपदा हत्या अद्य नद्यात मोदेत साधुरपि वृश्चिकसर्प हत्या हत्या इति संपदा प्रथमान्तं संपदा नहीं ये तत्र श्रीमद्भागवते वर्तते मोदेत साधुरपि जी वृश्चिकसर्प हत्या जी तो दस्तिक सर्प हत्या साधु हत्यया हत्यया इति अशुद्धं भवति मन्ये जी जी संपदा तत्र साधुरपि हन् हन् इति इत्यस्मिन् जी जी संपदा कश्चित् प्रत्ययः लगति तेन हत्या इत्येव रूपं भवति। केवल केवल हत्या शब्द से प्रवाह साधुना से संपदा अच्छा दस्तिक निश्चित कर्म यदि पूर्व पदे तदा एव हत्या शब्द प्रयुज्यते। मोदेत साधुरपि वृश्चिकसर्प हत्या अत्र बहु चतुर्विधा त्रिविधा अनुग्रह वर्तते त्रिविधे अनुग्रहे त्रिविधे अनुग्रहे यत्र उत्कृष्टस्य रक्षणार्थम् अपकृष्टस्य निग्रहः क्रियते तत्र सपुण्यप्रदो वधः इति कश्चित् वचनप्रामाण्यम् अन्ये कस्मिंश्चित् पुराणे एवं वर्तते। एकस्मिन् यत्र निधनं प्रापिते दुष्टचारिणी बहूनां भवति क्षेमं तत्र पुण्यप्रदो वधः। तो एकस्य निधनेन यत्र बहूनां रक्षणं भवति तो तत्र पुण्यप्रदः वधः भवति जी जी संपदा इत्यादि। तत्र उदाहरणं भागवते विवर्तते मोदेत साधुरपि वृश्चिकसर्प हत्या जी संपदे तो इत्यादि वचन प्रामाण्यात् न दोषः। यथा राज्ञां मृगयासु प्रजानुग्रहार्थं व्याघ्रादिवधम् एते हरिणादिवधं वा ये हरिणाः सस्यं खादन्ति एकस्मिन्नेव निमिषे सम्पूर्णं सस्यं नाशयन्ति तो येषां वधे ते किं भवति राज्ञाम् अपकृष्टस्य राज्ञां प्रजायाः प्रजानुग्रहाय एव तद् धनुर्दण्डाः हरिणादीनां वधे दोषः नास्ति। व्याघ्रादिवधश्च चोरादिवधश्च उभयानुग्रहार्थं दण्डः राजदण्डेन शुच्यते। चौरादिभ्यः ये केचन राजदण्डेन शुध्यति अर्थात् यैः चौरादिषु हिंसादिषु प्रवृत्ताः ते यदि राजभिः दण्ड्यन्ते
तदनन्तरं तेषां नरकनिपातः न भवति, ते नारकिनः न भवन्ति। तो अत्र एवं भवति। ये शर्मा-महाभागाः सम्यक् जानन्ति। राजदण्डेन शुध्यति इति उक्ते केवलं धार्मिकेन राज्ञा दण्डिताः शुध्यन्ति, यद्वा यः कश्चिदपि येन केनापि राज्ञा दण्डितः पाप्मना शुध्यति। अस्य राजपदे व्यवस्था कथं? राजपदे प्रतिष्ठितः यः कोऽपि यदि दुष्टस्य दण्डं ददाति तर्हि तस्य तु दण्डदानेन तत्र शुद्धिर्भवितुमर्हति। राजा कदा कीदृशो भवति तत्र नास्ति तात्पर्यम्। स्थितः राजा धार्मिक एव स्यात् इति तु अस्ति शास्त्रीयसिद्धान्तः। राजा प्रकृतिरञ्जनात्, राजा शब्दस्य अर्थः यः प्रकृतिरञ्जनं करोति सः विरञ्जनात् राजा भवति शोभनं। किन्तु अत्र एवं प्रोक्तं यदि राजानः विधार्मिकाः अधार्मिकाः वा स्युः, तो तस्य गृहे अस्माकं यत् सुकृतं तत्तत्र अपराधं मन्यते। यदत्र अपराधं तत्तेन सुकृतं मन्यते। तो दण्ड्यादण्ड्यव्यवस्था अपि धार्मिके अधार्मिकेषु अन्यत्र यद्यपि इदानीमपि एकः मम कश्चित् मम परिचितः आगतः आरभीकदेशात्। तो तत्र दण्डविधानं कथं भवति भो मया पृष्टः। तो तेषां ये तत्र हिन्दवः ये मुस्लिं व्यतिरिक्ताः सन्ति तेषां दण्डविधानं तेषामेव धर्मानुसारेण भवति। एवं। तो अत्र राजदण्डेन शुध्यति, अत एव तत्र ये राजभिः दण्डिताः नरकनिपातात् रक्ष्यन्ते, अत एव एतेषां निग्रहः एव अनुग्रहः। तो तत्र वीप्सा आसीत् यत् राजदण्डः केन राज्ञा दण्डितः। भवतां मते यः कश्चिदपि राजा स्यात् दण्डस्य शास्त्रीयत्वात् यथा औषधस्य शास्त्रीयत्वात् रोगनिवारकत्वं केनापि वैद्येन दीयते चेत् औषधि रोगनिवारकता अस्ति एव तत्र। दुष्टः कश्चित् वैद्योपि यदि सद् औषधिं ददाति तर्हि औषधे प्रभावस्तु भवत्येव। अक्षुण्णता तो स्वरूपतः। अस्मिन् पक्षे तु ये दृष्टान्ते वैषम्यं समायाति। वैद्येन औषधिः तत्र औषधिः तत्र भवति रोगादि अपाकरणाय प्रक्षम्। औषधि येन केनापि यस्य केन हस्तेन तद्दीयते तदवा क्रियते। किन्तु राज्ञा राजदण्डेन शुध्यति। यदि राजा स्वतः अधार्मिकः विधार्मिकः वा राजा, तेन अस्माकं धर्मे यत् दण्ड्यः तं तद्रीत्या तेन दण्ड्यते। तो तस्य राज्ञा दण्डितः नरकात् नरकनिपातात् रक्षितः किं? यद्वा राजभिः दण्डितः यदो हि राजा दण्डं नार्हति। राजानः तु भवन्ति सर्वदेवमयो वेदमयो विप्रः सर्वदेवमयोऽप्यहम्। राजानः सर्वदेवमया भवन्ति। विधिपूर्वकम् अभिषिक्तस्य राज्ञा दण्डितः भवति, राजस्य निरये निपातः न भवति। यद्वा भवतां मते येन केनापि यथा दृष्टान्ते साधर्म्यं निवारकत्वम् अस्ति। दोषनिवारकत्वमेव तत्र औषध्यां यथा भवति तथैव दण्डेपि भवति। उभयोः सादृश्यम् अस्ति। वैद्यः राजा वा यथा कथञ्चित् भवतु, तत्र सादृश्यं केवलं तस्मिन् अर्थे अस्ति, निवारकत्वार्थे। अतः दण्डस्य शास्त्रीयत्वात् शास्त्रीयविधानेन कश्चित् अधार्मिकोऽपि यदि दण्डं दास्यति तर्हि यस्य दण्ड्यः अस्ति तस्य शुद्धिर्तु भविष्यत्येव। शोभनम्। राजदण्डेन और अयं प्रसंगः निरूपितः। हाँ जी, पंचमस्कन्धे जड़ चरित्रे रघुवंश संवादे इस विषयः विचारितः स्मः तदा। तदा राजदण्डादीनां नीतिलत्वं परमार्थतया नाङ्गीकृतं स्म। तदा औपचारिक सामान्य स्थूल व्यवहार है तुम शक्यते, परन्तु परमार्थतया तो एका वर्तते रामे शासते राजे। तत्र धार्मिकराजभिः राजभिर्धृतदण्डास्तु कृत्वा पापानि मानवाः निर्मला स्वर्गमायान्ति सन्तः सुकृतिनो यथा। तो अत्र भवति भवतां मते रामचन्द्रमहाभागानां मते तु यः कश्चिदपि राजा यं कमपि
दण्डयति स तेन पाप्मना प्रमुक्तः सन् स्वर्गीयः भवति अर्थात् तस्य निरयनिपातात् तस्य शुद्धिर्भवति सन्निरये नरकं न निपतति। आचार्य दण्डस्य शास्त्रीयत्वं स्यात् स्वातन्त्र्येण दण्डं न ददातु कश्चित् दुष्टः ददाति चेत् तेन किं अच्छा तत्र राजा सैनाधिपत्यम् और किं राज्यं दण्डाधिपत्यं वेदशास्त्रविदर्हति इत्यपि उक्तं। धर्मानुसारमेव आचार्य। धर्मानुसारेणैव वेदशास्त्रविद्वेता राज्ञा यः दण्डः न्यस्यते तेन शुध्यति यद्वा येन केनापि तत्र औषधाहे केषाञ्चित् मते औषधि दृष्टान्ते तु तत्र औषधाहे रोगं दहति इति औषधि अनया व्यक्त्या तत्र औषधिनिष्ठं भवति रोगनिवृत्तिः औषधिसेवनेन न तु वैद्यनिष्ठम्। एवम् आचार्य। तो कुवैद्येन दत्तेन औषधिना किं रोगनिवृत्तिः भवति न वा इत्यपि सन्दिग्धं तत्र सन्देहः। स्वरूप सती शक्ति यथा अग्नौ तथा औषध्यमपि स्वरूप सती शक्ति आधुनिका वैद्याः ये रूप्यकाणि गृहीत्वा दुष्टाः अपि अधिकानि रूप्यकाणि गृहीत्वा औषधं ददति तेषाम् औषध्यापि रोगनिवारणं भवति। येन दत्ता ये छदम औषधि मृषा औषधि दानेन यदि रोगनिवृत्तिः न भवति तत्र संवादि भ्रमेण विसंवादि भ्रमेण वा तो तत्र तद्वत् किम् अधार्मिकेण राज्ञा यस्तं दण्डं तत्र तत् किं शुद्धाय तत्र शोधनाय भवति और स्वर्गाय भवति न वा इति सन्देहः। दण्डस्य शास्त्रीयत्वात् तत्र अप्रतिहत शक्तित्वात् तत्र शास्त्राविरुद्धत्वात् तत्र भवितुम् अर्हति इति मन्मतम् आचार्य अत्र भवतातु तो एवमेव राधान्त्यते यत् धार्मिकेन राज्ञा दण्डविधानेन शास्त्रोक्तेन दण्डविधानेन यः दण्ड्यते स शुध्यति और तस्य स तु नारकी न भवति और तस्य सस्वर्गीयः भवति एवम् स्वर्गं प्रयाति। किन्तु अत्र निर्मलाः स्वर्गमायान्तु सन्तः सुकृतिनो यथा तेन हि प्रजानुग्रह इव राजभिर्धृदण्डास्तु कृत्वा पापानि मानवाः निर्मला स्वर्गमाया कृत्वा पापानि तत्र पाप्मा अपि शास्त्रोक्तानि एव पाप्मानि निषिद्धानि सन्तु। यवनराजे गोहत्यादि ब्रह्महत्यादि पातकानां महापातकानि न मन्यन्ते। तो यवनराज्ये मया गोहत्या त्वं मम दण्डेन त्वं शुद्धः इतः परं त्वं स्वर्गं यास्यति तव त्वं नारकी न भविष्यति इति वक्तुं न शक्यते। ते तु दुर्दान्ता आचार्य भागिना एव न भवितुम् आये इति अत्रैव समाधानं भवता कृतं कि येषु राज इति पदं न सुसङ्गच्छति। एवम् आचार्य। वचन प्रामाण्यात् चौरानुग्रहश्च भवति प्रत्युत अत्र चौरानुग्रहे तु वर्तते प्रत्युत विविधोऽप्ययं निग्रहो गुण एव। अत्र मूलतः त्रिप्रकारः यः त्रिविधः निग्रह गुण एव। परनिग्रह परार्थं निग्रह्यार्थम् अर्थः तत् निगृह्य व्यतिरिक्तार्थः उभयानुग्रहात् तत्र उभयानुग्रहार्थः तद् राज्ञां तत्र प्रसङ्गः नास्ति किन्तु निग्रह्य अनुग्रहार्थः भवति राजदण्डः। तत्र राजसु धार्मिकेषु सत्सु एवं भवितव्यम्। शङ्खलिखितः कदाचित् परद्रव्यापहार इति पाप्मना आत्मानं शोधयितुं स्वहस्तेनैव स्वहस्तौ छित्त्वा राज्ञां पुरतः गतः। परस्वापहरणस्य दण्डः करच्छेदनं विधीयते शङ्खलिखितस्मृत्याम्। तो स्वयं तन्न भवति राजदण्डेनैव शक्यते स्वयं तु विहितप्रायश्चित्तं विधाय एव कदाचित् उद्धारः वरं स्यात्। एवम् आचार्य।
अत्र त्रिविधो निग्रह तदधिकृत देव मनुष्यादि मूर्ति द्वारकः महाप्रलये सर्वसंहारकः साक्षात् परमेश्वरः। अत्र निग्रह कृत्य प्राधान्येन निग्रह अविरुद्रस्येव स्वीकृतः। पापक्षपणेन नरकादिनिपातनुरूपनिग्रह पापक्षपणेन तत्तदनुग्रहार्थम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेऽपि साध्वी। अतीव साध्वी मतिः, यतो हि रिपवोऽपि असुरादयः अपि स्वर्गं प्रयान्तु। यस्य भङ्ग्या एवमपि सूच्यते, अस्य ये किं वर्तते दिवाकरमहाभागा, ये छलबलेन राज्यम् अधिगच्छन्ति ते भवन्ति असुराः। ये विधिपूर्वकं बुद्धिबलेन धर्मानुष्ठानेन सुकृतमुपार्जयि राजानः भवन्ति ते भवन्ति देवाः। तो भगवती न केवलं देवान् स्वराज्ये तेषां स्वराज्ये स्थापयति, अपि तु असुरान् निगृह्य तेपि सुकृतेन राजपदवीं प्रापयति। तेति साध्वी सतु संसाराध्य चिरगता गतचिन्नानां महासुषुप्त्यापादनेन तत्तदनुग्रहात् तत्परमेश्वरस्य एव अनुग्रह कृत्यं न तु इतरेषाम् इति शिवार्कमणिदीपिकाकारः। ये पुत्र निग्रहा केचित् ब्रह्मादिषु निदर्शिता ते विलोकहिता यैव कृता श्रीकण्ठमूर्तिना। श्रीकण्ठमूर्ति परमेश्वरेण लोकानां हितार्थाय ये पुत्र निग्रह केचित् ब्रह्मादिषु निदर्शिता, ये पुत्र निग्रह तेपि लोकहितार्थाय एव कृता श्रीकण्ठमूर्तिना अखण्डस्थाय साधिपत्यं हि श्रीकण्ठस्य न संशयः। ये बहुधा ज्ञायते किं वर्तते, एकः श्लोकः वर्तते महिम्नस्तोत्रे, फलावण्याशंसा धृतमहिमदिव्यं तव वपुः। स्मर्यते भविवर्जी? पठ्यतां फलावण्याशंसा ऋतमनुशमन्यादृणवत् पुरः दृष्ट्वा पुरोमथनपुष्पाय यदि स्त्रैणं देवी त्ववत वरदा मुग्धा युवतया श्मशानेश्वर प्रीता। यत् रीलमयीषु मृष्यस्य वपुषा। इदानीं ये अत्र रीलमयीषु मृष्यस्य वपुषा अस्मिन् श्लोके वर्तते। अस्य पूर्वार्थं किम् अस्ति? पुत्रनिग्रहस्य समासः पुत्रेण निग्रह इति समीचीनं प्रतीयते। पिता संसाधृतधनुषमन्या यत्रणवत् पुराप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिहदते हार्दघटनात् तवैति। अवैति त्वामद्धा वदवरदमुग्धा युवतया इति नहि। अस्य उत्तरार्धं वर्तते रीलामयीषु मृष्यस्य वपुषा। अस्य पूर्वार्धम् प्रजानाथं नाथा प्रसभमविगं स्वां दुहितरं गतं रोहित भूतां रीरमयीषु मृष्यस्य धनुष्पाणैर्यातं देवमपि सपत्रा कृतममुं त्रिसन्तं तेत्यापि त्यजति न मृगव्याधरवसा। प्रसन्तं तेद्यापि त्यजति न मृगव्याधरवसा। तत्र पुत्रनिग्रहः केचित् ब्रह्मादिषु निदर्शिताः तेऽपि लोकहिता एव कृता श्रीकण्ठमूर्तिना। अंडस्य आधिपत्यं हि श्रीकण्ठस्य न संशयः। श्रीकण्ठाख्यां शिवौ मूर्तिः क्रीडन्तीम् अधितिष्ठति, तत्र श्रीकण्ठेन मूर्तिना ब्रह्मादयः निग्रहीता। एवमपि अस्य अर्थः ऊहितुं शक्यते। सदोषा एव देवाद्या निग्रहीता यथोचितं, ततस्तेऽपि विपापमानः प्रजाश्च विगतज्वराः। निग्रहोऽपि स्वरूपेण विदुषां न जुगुप्सितः। अतएव हि दण्ड्येषु दण्डो राज्ञां प्रशस्यते। तत्र वै कस्मिन् कस्य आसीत् येन पृथु चरित्रे वर्तते श्रीमद्भागवते। नादण्ड्यां दण्डयत्येष। राज्ञां गुणभूतः दण्ड्येषु दण्डो राज्ञां प्रशस्यते, तद्विपरीतम् अदण्ड्येषु दण्डः
न प्रशस्यते यत् सिद्धिरीश्वरत्वेन कार्यावर्गस्य कृत्स्नशः न सदि चेदीशतां कुर्यात् जगतः कथम् ईश्वरः जगतां कथम् ईश्वरः इति तदा विषण्णानाम् ईश्वरः ईश्वरः ईश्वरस्य ईश्वरस्य तन्निदर्शनं स कथं दूष्यते सद्भिर् असतामेव निग्रहात् असतामेव निग्रहात् तत्र ईश्वरे ऐश्वर्यं न दुष्यति इति यावत् तत्र शैवागमिके शैव निग्रह नाम खल निग्रह और अवनं भवति सज्जनानाम् अवनं सज्जनानां रक्षणं भवति अनुग्रह इत्येव अन्यत्र किन्तु प्रत्यभिज्ञाशास्त्रे ईश्वरः स्वयं स्वात्मानं यदानीं तिरोदधाति तद्भवति तिरोधानकृत्य पञ्चकृत्यः परमेश्वर इत्यनेन पञ्चकृत्येषु चतुर्थकृत्यः अत्र निग्रहः भवति अन्यत्र भवति तिरोधानम् अच्छा सा लोके न च विद्वेषपूर्वकं न हि द्वेष्टि पिता पुत्रं यो निगृह्यापि शिशक्षवे आचार्याणां विषयेपि एवं प्रोक्तं न विशोक्षितेन सामृतेन हस्तेन पाणिना आचार्याः घ्नन्ति न विशोक्षितैः एवं पुत्रादिविषयेपि न हि द्वेष्टि पिता पुत्रं यो निगृह्यापि शिक्षयेत् पुत्रस्य शिक्षणादौ तत्र पितुः किमपि रोषामर्ष और क्रोधपारुष्यादि विधौ निग्रहः शास्त्रसम्मतं वर्तते किन्तु शिरसि न ताडयेत् तत्र पृष्ठे ताड्यते एवं च यद्यपि परमेश्वरस्य इदानीं जनैः नैव ज्ञायते कश्चित् शिरसि ताडयति कश्चित् कर्णौ उत्पाटयति तत्तु तेषां राजभिः निग्रहः भवति पृष्ठे किमपि ताडिते सति तन्न भवति तथापि नासौ तमो मूलकः तमसः परस्ताद् इत्यादि वचन विरोधात् किन्तु क्रोधम् आहारयन् तीव्रम् इति रामायणोक्तरीत्या दुष्टनिग्रहार्थम् आहार्यः तद्वदेव इति तो अत्र त्रिविधः निग्रह और एतेषां कस्य कृते तत्र राजदण्डादीनाम् उदाहरणं द्वितीये तृतीये यत्र निग्रह्यस्य उद्धारार्थम् उभयोद्धारार्थम् और एकस्य निग्रह्यस्य उद्धार्यस्य उद्धारार्थं तत्र त्रिविधं निग्रहं परिभाष्य अस्य राजदण्डादि प्रसंगेन तत् राजदण्डादिवत् परमेश्वरस्य निग्रहः भवति तेन निग्रह्यस्य एव अनुग्रहः भवति अर्थात् अनुग्रहाय एव तर्हि प्रोक्तं माहेश्वराभिनवगुप्ताचार्येण परात्रिष्काविवृत्तो वस्तुतः तु परमेश्वर अनुग्रह प्राधान्यम अनुग्रहस्य एव सृष्टि स्थिति लय तिरोधान एतान्नपेक्षा वस्तुतः परमेश्वरस्य अनुग्रहकृत्यस्य एव प्राधान्यम वर्तते इति माहेश्वराभिनवगुप्तः इदाग्रेष्वः विचारेषाम् अद्य बहुविलम्बः जातः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघन स्वात्मा परमार्थावभासिने प्रणम्यन्ते नर नर